चरकसंहिता निदानस्थानं पञ्चमोऽध्यायः कुष्ठनिदानम्। अथातः कुष्ठनिदानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। सप्तद्रव्याणि कुष्ठानां प्रकृतिर्विकृतिमापन्नानि भवन्ति। तद्यथा त्रयो दोषा वातपित्तश्लेष्माणः प्रकोपणविकृताः, दूष्याश्च शरीरधातवस्त्वङ्मांसशोणितलसिकाश्चतुर्धा दोषोपघातविकृता इति। एतत् सप्तानां सप्तधातुकमेवङ्गतमाजननं कुष्ठानाम्। अतः प्रभवाण्यभिनिर्वर्तमानानि केवलं शरीरमुपतपन्ति। न च किञ्चिदस्ति कुष्ठमेकदोषप्रकोपनिमित्तम्। अस्ति तु खलु समानप्रकृतीनामपि कुष्ठानां दोषांशांशविकल्पानुबन्धस्थानविभागेन वेदनावर्णसंस्थानप्रभावनामचिकित्सितविशेषः। स सप्तविधोऽष्टादशविधो अपरिसङ्ख्येयविधो वा भवति। दोषा हि विकल्पनैर्विकल्प्यमाना विकल्पयन्ति विकारान् अन्यत्रासाध्यभावात्। तेषां विकल्पविकारसङ्ख्याने अतिप्रसङ्गमभिसमीक्ष्य सप्तविधमेव कुष्ठविशेषमुपदेक्ष्यामः। इह वातादिषु त्रिषु प्रकुपितेषु त्वगादींश्चतुरः प्रदूषयत्सु वातेऽधिकतरे कपालकुष्ठमभिनिर्वर्तते। पित्ते त्वौदुम्बरं श्लेष्मणि मण्डलकुष्ठं, वातपित्तयोर्रुष्यजिह्वं पित्तश्लेष्मणोः पुण्डरीकं, श्लेष्ममारुतयोः सिद्मकुष्ठं, सर्वदोषाभिवृद्धौ काकणकमभिनिर्वर्तते। एवमेष सप्तविधः कुष्ठविशेषो भवति। स चैष भूयस्तरतमतः प्रकृतौ विकल्प्यमानायां भूयसीं विकारविकल्पसङ्ख्यामापद्यते। तत्रेदं सर्वकुष्ठनिदानं समासेनोपदेक्ष्यामः। शीतोष्णव्यत्यासमनानुपूर्व्योपसेवमानस्य तथा सन्तर्पणापतर्पणाभ्यवहार्यव्यत्यासं मधुफाणितमत्स्यलकुचमूलककाकमाचीः सततमतिमात्रमजीर्णे च समश्नतः चिलिचिमयि च पयसा हायनकयवकचीनकोद्दालककोरदूषप्रायाणि चान्नानि क्षीरदधितक्रकोलकुलत्थमाशातसी कुसुम्भस्नेहवन्ति। एतैरेवातिमात्रं सुहितस्य च व्यवायव्यायामसन्तापानत्युपसेवमानस्य भयश्रमसन्तापोपहतस्य च सहसा शीतोदकमवतरतः विदग्धैश्चाहारजातमनुल्लिख्य विदाहीन्यभ्यवहरतः छर्दी च प्रतिघ्नतः स्नेहांश्चातिचरतः। त्रयो दोषाः युगपत्प्रकोपमापद्यन्ते। त्वगादयश्चत्वारः शैथिल्यमापद्यन्ते। तेषु शिथिलेषु दोषाः प्रकुपिताः स्थानमधिगम्य सन्तिष्ठमानास्तानेव त्वगादीन् दूषयन्तः कुष्ठान्यभिनिर्वर्तयन्ति। तेषामिमानि पूर्वरूपाणि भवन्ति। तद्यथा अस्वेदनमतिस्वेदनं, पारुष्यमतिश्लक्ष्णता, वैवर्ण्यं कण्डूर्निस्तोदः, सुप्तता परिदाहः, परिहर्षो लोमहर्षः, खरत्वमूष्मायणं गौरवं, श्वयथुर्विसर्पागमनमभीक्ष्णै च काये कायच्छिद्रेषूपदेहः, पक्वदग्धदष्ट भग्नक्षतोपस्खलितेष्वतिमात्रं वेदना, स्वल्पानामपि च व्रणानां दुष्टिरसंरोहणै चेति। ततोऽनन्तरं कुष्ठान्यभिनिर्वर्तन्ते। तेषामिदं वेदनावर्णसंस्थानप्रभावनामविशेषविज्ञानं भवति। तद्यथा रूक्षारुणपरुषाणि विषमविसृतानि खरपर्यन्तानि तनून्युद्वृत्तबहिस्तनूनि सुप्तवत्सुप्तानि हृषितलोमाचितानि निस्तोदबहुलान्यल्पकण्डू
दाहपूयलसिकान्याशुगतिसमुत्थानान्याशु भेदीनि जन्तुमन्ति कृष्णारुणकपालवर्णानि च कपालकुष्ठानीति विद्यात्। ताम्राणि ताम्रखररोमराजीभिरवनद्धानि बहलानि बहुबहलपूयरक्तलसिकानि कण्डूक्लेदकोथदाह पाकवन्ति आशुगतिसमुत्थानभेदीनि ससन्तापक्रिमीणि पक्वोदुम्बरफलवर्णान्यौदुम्बरकुष्ठानीति विद्यात्। स्निग्धानि गुरूण्युत्सेधवन्ति श्लक्ष्णस्थिरपीतपर्यन्तानि शुक्लरक्तावभासानि शुक्लरोमराजीसन्तानानि बहुबहलशुक्लपिच्छिलस्रावीणि बहुक्लेदकण्डूक्रिमीणि सक्तगतिसमुत्थानभेदीनि परिमण्डलानि मण्डलकुष्ठानि विद्यात्। परुषाण्यरुणवर्णानि बहिरन्तश्यावानि नीलपीतताम्रावभासान्याशुगतिसमुत्थानानि अल्पकण्डूक्लेदक्रिमीणि दाहभेदनिस्तोदबहुलानि शूकोपहतोपमवेदनान्युत्सन्नमध्यानि तनुपर्यन्तानि कर्कशपीडकाचितानि दीर्घपरिमण्डलानि ऋष्यजिह्वाकृतीनि ऋष्यजिह्वानीति विद्यात्। शुक्लरक्तावभासानि रक्तपर्यन्तानि रक्तराजीशिरासन्ततान्युत्सेधवन्ति बहुबहलरक्तपूयलसिकानि कण्डूक्रिमिदाहपाकवन्ति आशुगतिसमुत्थानभेदीनि पुण्डरीकपलाशसङ्काशानि पुण्डरीकाणीति विद्यात्। परुषारुणानि विशीर्णबहिस्तनूनि अन्तःस्निग्धानि शुक्लरक्तावभासानि बहूनि अल्पवेदनानि अल्पकण्डूदाहपूयलसिकानि लघुसमुत्थानानि अल्पभेदक्रिमीणि अलाबुपुष्पसङ्काशानि सिध्मकुष्ठानीति विद्यात्। काकणन्तिकावर्णानि आदौ पश्चात्तु सर्वकुष्ठलिङ्गसमन्वितानि पापीयसा सर्वकुष्ठलिङ्गसम्भवेन अनेकवर्णानि काकणानीति विद्यात्। तानि असाध्यानि साध्यानि पुनरितराणि तत्र यदसाध्यं तदसाध्यतान्नातिवर्तते साध्यं पुनः किञ्चित् साध्यतामतिवर्तते कदाचिदपचारात्। साध्यानि हि षट् काकणकवर्ज्यानि अचिकित्स्यमानानि अपचारतो वा दोषैरभिष्यन्दमानानि असाध्यतामुपयान्ति। साध्यानामपि हि उपेक्ष्यमाणानां त्वङ्मांसशोणितलसिकाकोथक्लेदसंस्वेदजाः कृमयो अभिमूर्च्छन्ति ते भक्षयन्तस्त्वगादीन् दोषाः पुनर्दूषयन्त इमानुपद्रवान् पृथक् पृथगुत्पादयन्ति। तत्र वातः श्यावारुणवर्णं परुषतामपि च रौक्ष्यशूलशोषतोदवेपथुहर्ष सङ्कोचायासस्तम्भ सुप्तिभेदभङ्गान् पित्तं दाहस्वेदक्लेदकोथ स्रावपाकरागान् श्लेष्मात्वस्य शैत्यशैत्यकण्डूस्थैर्य गौरवोत्सेधोपस्नेहोपलेपान् कृमयस्तु त्वगादीश्चतुरः शिराः स्नायूश्चास्थीन्यपि च तरुणान्याददते। अस्यां चैवावस्थायामुपद्रवाः कुष्ठिनं स्पृशन्ति तद्यथा प्रस्रवणमङ्गभेदः पतनान्यङ्गावयवानां तृष्णाज्वरातिसार दाहदौर्बल्यारोचकाविपाकाश्च तथाविधमसाध्यं विद्यादिति। भवन्ति चात्र साध्योऽयमिति यः पूर्वन्नरो रोगमुपेक्षते स किञ्चित्कालमासाद्य मृत एवावबुध्यते। यस्तु प्रागेव रोगेभ्यो रोगेषु तरुणेषु वा भेषजं कुरुते सम्यक् स चिरं सुखमश्नुते। यथा ह्यल्पेन यत्नेन छिद्यते तरुणस्तरुः स एवातिप्रवृद्धस्तु छिद्यतेति प्रयत्नतः। एवमेव विकारोऽपि तरुणः साध्यते सुखं विवृद्धः साध्यते कृच्छ्रादसाध्यो वापि जायते। तत्र श्लोकः
संख्याद्रव्याणि दोषाश्च हेतवः पूर्वलक्षणं रूपाण्युपद्रवाश्चोक्ताः कुष्ठानां कौष्ठिके पृथक् इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने कुष्ठनिदानं नाम पञ्चमोऽध्यायः।